ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Valmiki Ramayana session. We are in Ayodhya Kanda. We have finished first 7 sargas. We'll quickly get into the 8th sarga. Try to finish and make a few verses of 9th sarga if possible today. So, see. Lalitama, we can take you before you alight to your temple visit. Let's start. Mantharatvabhyasuyena मन्थरातभ्यसूयेन उत्सृज्याभरणं हि तत् उत्सृज्याभरणौ हि तत् उवाचेदन्ततो वाक्यम् उवाचेदन्ततो वाक्यम् कोपदुःखसमन्विता कोपदुःखसमन्विता हर्षं किमर्थमस्थाने हर्षं किमर्थमस्थाने कृतवत्यसि बालिशे कृतवत्यसि बालिशे शोकसागरमध्यस्थम् शोकसागरमध्यस्थम् नात्मानमवबुध्यसे नात्मानमवबुध्यसे मनसा प्रसहामि त्वाम् मनसा प्रसहामि त्वाम् देवि दुःखार्दिता सती देवी दुःखार्दिता सती यच्छोचितव्ये हृष्टासि यच्छोचितव्ये हृष्टासि प्राप्य त्वं व्यसनं महत् प्राप्य त्वं व्यसनं महत् शोचामि दुर्मतित्वन्ते शोचामि दुर्मतित्वन्ते काहि प्राज्ञा प्रहर्षयेत् काहि प्राज्ञा प्रहर्षयेत् अरे सपत्नी पुत्रस्य अरे सपत्नी पुत्रस्य वृद्धिं मत्योरिवागता वृद्धिं मृत्योरिवागताम् भरतादेव रामस्य भरतादेव रामस्य राज्यसाधारणाद्भयम् राज्यसाधारणाद्भयम् तद्विचिन्त्य विषण्णास्मि तद्विचिन्त्य विषण्णास्मि भयं भीताद्धिजायते भयं भीताधिजायते लक्ष्मणो हि महाबाहू लक्ष्मणो हि महाबाहू रामं सर्वात्मना गतः रामौ सर्वात्मना गतः शत्रुघ्नश्चापि भरतम् शत्रुघ्नश्चापि
ಸಾರಿ ಶತ್ರುಘ್ನಶ್ಚಾಪಿ ಭರತಂ काकुत्स्थं लक्ष्मणो यथा काकुत्स्थलक्ष्मणो यथा प्रत्यासन्नक्रमेणापि प्रत्यासन्नक्रमेणापि भरतस्यैव भामिनी भरतस्यैव भामिनि राज्यक्रमो विसृष्टस्तु राज्यक्रमो विसृष्टस्तु तयोस्तावद्यवीयसोः तयोस्तावद्यवीयसोः विदुषः क्षत्रचारित्रे विदुषहो क्षत्रचारित्रे विदुषः विदुषः क्षत्रचारित्रे प्राज्ञस्य प्राप्तकारिणः प्राज्ञस्य प्राप्तकारिणः भयात् प्रवेते रामस्य भयात् प्रवेपे रामस्य चिन्तयन्ती तवात्मजम् चिन्तयन्ति तवात्मजम् सुभगा किल कौसल्या सुभगा किल कौसल्या यस्याः पुत्रोऽभिषेक्ष्यते यस्याः पुत्रोऽभिषेक्ष्यते यौवराज्येन महता यौवराजेन महता श्वः पुष्येण द्विजोत्तमैः श्वः पुष्येण द्विजोत्तमैः प्राप्तां वसुमतीं प्रीतिम् प्राप्तां वसुमतीं प्रीतिम् प्रतीतां हतविद्विषम् प्रतीतां हत विद्विषम् उपस्थास्यसि कौसल्याम् उपस्थास्यसि कौसल्याम् दासीव त्वं कृताञ्जलिः दासीव त्वं कृताञ्जलिः Okay, so much. मन्थरातभ्यसूयैनाम् उत्सृज्याभरणौ हि तत् उवाचेदन्ततो वाक्यम् को बदुःखसमन्विता हर्षं किमर्थमस्थाने कृतवत्स्यसि बालिशे शोकसागरमध्यस्थम् नात्मानमवबुध्यसे मनसा प्रसहामि त्वाम् देवी दुःखातिदासति यच्छोचितव्ये हृष्टासि प्राप्य त्वं व्यसनं महत् शोचामि दुर्मति त्वं ते काहि प्राज्ञा प्रहर्षयेत् अरेः सपत्नी पुत्रस्य वृद्धिं मृत्योरिवागताम् भरतादेव रामस्य राज्यसाधारणात् भयम् तत्विचिन्त्य विषण्णास्मि भयं भीताधिजायते लक्ष्मणो हि महाबाहु रामौ सर्वात्मना गतः शत्रुघ्नश्चापि भरतं काकुत्स्थलक्ष्मणो यथा प्रत्यासन्नक्रमेणापि भरतस्यैव भामिनि राज्यक्रमो विसृष्टस्तु तयोस्तावद्यवीयसोः विदुषः क्षत्रचारित्रे प्राज्ञस्य प्राप्तकारिणः भयात् प्रवेपे रामस्य चिन्तयन्ति तवात्मजम् सुभगा किल कौसल्या यस्याः पुत्रोऽभिषेक्ष्यते यौवराज्येन महता श्वः पुष्येण द्विजोत्तमैः प्राप्तां वसुमतीं प्रीतिम् प्रतीतां हत विद्विषम् उपस्थास्यसि कौसल्याम् दासीव त्वं कृताञ्जलिः. Thank you. Thank you, Lalita. Thank you, Shaji. Look at your sincerity, carrying the book in spite of your traveling.
Censuring Kaikeyi and throwing away the said jewel gifted by her, however, Manthara thereupon spoke to her as follows. Full of indignation at the nonchalant attitude of Kaikeyi and sorrow at her inevitable ruin. Wherefore have you expressed joy, O foolish lady, when there is no occasion for it? Obviously, you do not perceive yourself surrounded by an ocean of grief. Afflicted as I am with sorrow, O royal lady, I mentally laugh at you in that even on meeting with a great calamity you feel rejoiced where there is no reason to mourn. Where there is reason to mourn. I pity perverseness of your mind. For else, what wise lady could exult over the prospective exaltation of a stepson, a veritable foe, any more than on the imminent advance of death? Ram has every cause for fear from Bharat alone, so has an equal claim to sovereignty. I'm sad to ponder that, for danger naturally follows to the man who is feared from an individual seized with fear. The mighty arm Lakshmana, of course, follows Ram with all his being, and Shatrughna too is follower of Bharata in the same way as Lakshmana is of Ram. According to the order of seniority too, the claim to the throne of Ayodhya of Bharata alone can be pressed. That of Lakshmana and Shatrughna, who are both junior to Bharata, is out of the question, O proud lady. I shudder with fear to think of the danger to your son from Ram, who is not only learned and well versed in the conduct of a Kshatriya, but also promptly does what is called for. Fortunate indeed is Kausalya, whose son is going to be invested with the great office of Prince Regent tomorrow under the asterism Pushya by the foremost of Brahmanas. With joined palms, you will wait like a maidservant on Kausalya. When she has attained the rulership of the globe and disposed of her enemies in the person of Bharata, and yourself and derived joy thereby, trusted as she is by her husband. मन्थरात्वभ्यसूयैना उत्सृज्याभरणं हि तत् उवाचेदन्ततो वाक्यं कोपदुःखसमन्विता हर्षं किमर्थमस्थाने कृतवत्यसि बालिशे शोकसागरमध्यस्थं नात्मानमवबुध्यसे मनसा प्रसहामि त्वा देवि दुःखार्दिता सती यच्छोचितव्ये हृष्टासि प्राप्य त्वं व्यसनं महत् शोचामि दुर्मतित्वन्ते काहि प्राज्ञा प्रहर्षये अरे सपत्नी पुत्रस्य वृद्धिं मृत्योरिवागताम् भरतादेव रामस्य राज्यसाधारणात् भयम् तद्विचिन्त्य विषण्णास्मि भयं भीताद्धिजायते लक्ष्मणो हि महाबाहु रामं सर्वात्मना गतः शत्रुघ्नश्चापि भरतं काकुत्स्थलक्ष्मणो यथा प्रत्यासन्नक्रमेणापि भरतस्यैव भामिनी राज्यक्रमो विसृष्टस्तु तयोस्तावद्यवीयसोः विदुषः क्षत्रचारित्रे प्राज्ञस्य प्राप्तकारिणः भयात् प्रवेते रामस्य चिन्तयन्ती तवात्मजम् सुभगा किल कौसल्या यस्याः पुत्रोऽभिषेक्ष्यते यौवराज्येन महता श्वः पुष्येण द्विजोत्तमैः प्राप्तां वसुमतीं प्रीतिं प्रतीतां हतविद्विषम् उपस्थास्यसि कौसल्यां दासीव त्वं कृताञ्जलिः. राधाकृष्णन् जी. एवं च त्वं सहास्माभिः तस्याः प्रेष्या भविष्यसि पुत्रश्च तव रामस्य
इष्यत्वं हि गमिष्यति प्रेष्यत्वं हि गमिष्यति हृष्टः खलु भविष्यन्ति हृष्टः खलु भविष्यन्ति रामस्य परमास्त्रियः रामस्य परमाः स्त्रियः अप्रहृष्टा भविष्यन्ति अप्रहृष्टा भविष्यन्ति नुशास्ते भरतक्षये स्नुषास्ते भरतक्षये तान् दृष्ट्वा परमप्रीताम् त्वां दृष्ट्वा परमप्रीताम् ब्रुवन्तीं मन्थरान्ततः ब्रुवन्तीं मन्थरां ततः रामस्यैव गुणान् देवी रामस्यैव गुणान् देवी कैकेयी प्रशंसः कैकेयी प्रजशंसः धर्मज्ञो गुणवान् दान्तः धर्मज्ञो गुणवान् दान्तः कृतज्ञः सत्यवान् शुचिः कृतज्ञः सत्यवान् शुचिः रामो राजसुतो ज्येष्ठः रामो राजसुतो ज्येष्ठः यौवराज्यमतोऽर्हति यौवराज्यमदोर्हति भ्रातॄन् भृत्यांश्च दीर्घायुः भ्रातॄन् भृत्यांश्च दीर्घायुः पितृवत् पालयिष्यति पितृवत् पालयिष्यति सन्तप्यसे कथं कुब्जे संतप्यसे कथं कुब्जे श्रुत्वा रामाभिषेचनम् श्रुत्वा रामाभिषेचनम् भरतश्चापि रामस्य भरतश्चाभिरामस्य ध्रुवं वर्षशतात् परम् ध्रुवं वर्षशतात् परम् पितृपैतामहं राज्यम् पितृपैतामहं राज्यम् अवाप्स्यति नरर्षभः अवाप्स्यति नरर्षभः सात्वमभ्युदये प्राप्ते सात्वमभ्युदये प्राप्ते दह्यमानेव मन्थरे दह्यमानेव मन्थरे भविष्यति च कल्याणे भविष्यति च कल्याणे किमिदं परितप्यसे किमिदं परितप्यसे यथा वै भरतो मान्यः यथा वै भरतो मान्यः तथा भूयोऽपि राघवः तथा भूयोऽपि राघवः कौसल्यातोऽतिरिक्तं च कौसल्यादोदिरिक्तं च मम शुश्रूषते बहु मम शुश्रूषते बहु राज्यं यदि हि रामस्य राज्यं यदि हि रामस्य भरतस्यापि तत्तदा भरतस्यापि तत्तदा मन्यते हि यथात्मानम् मन्यते हि यथात्मानम् यथा भ्रातॄंस्तु राघवः यथा भाद्रंस्तु राघवः भ्रा and not भा य- यथा भ्रातॄंस्तराघवः कैकेय्या वचनं श्रुत्वा कैकेय्यावचनं श्रुत्वा मन्थरा भृशदुःखिता मन्थरा भृशदुःखिता दीर्घमुष्णं विनिश्वस्य दीर्घमुष्णं विनिश्वस्य कैकेयीमिदमब्रवीत् कैकेयीमिदमब्रवीत् एवञ्च त्वं सहास्माभिः तस्याः प्रेष्या भविष्यसि पुत्रश्च तव रामस्य प्रेष्यत्वं हि गमिष्यति दृष्टा
खलु भविष्यन्ति रामस्य परमा स्त्रियः अप्रहष्टा भविष्यन्ति स्नुषास्ते भरदक्षये तान् दृष्ट्वा परमप्रीतां ब्रुवन्तीं मन्थरां ततः रामस्यैव गुणान् देवी कैकेयी प्रशशंसः धर्मज्ञो गुणवान् दान्तः कृतज्ञः सत्यवान् शुचिः रामो राजसुतो ज्येष्ठः यौवराज्यमदोर्हति भ्रातॄन् भृत्यांश्च दीर्घायुः पितृवत् पालयिष्यति संतप्यसे कथं कुब्ज संतप्यसे कथं कुब्जे श्रुत्वा रामाभिषेचनम् भरतश्चाभिरामस्य ध्रुवं वर्षशतात् परम् पितृपैतामहं राज्यम् अवाप्स्यति नरर्षभः सा त्वमभ्युदये प्राप्ते दह्यमानेव मन्थरे भविष्यति च कल्याणे किमिदं परितप्यसे कथा वै भरतो यथा मान्यः यथा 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 वै भरतो मान्यः तथा भूयोऽपि राघवः कौसल्यादोदिरिक्तं च मम शुश्रूषते बहु राज्यै यदि हि रामस्य भरतस्याभितस्तदा मन्यते हि यथात्मानं यथा भ्रातॄंस्तु राघवः कैकेय्या वचनं श्रुत्वा मन्थरा भृशदुःखिता दीर्घमुष्णं विनिश्वस्य कैकेयीमिदमब्रवीत्. Thank you, Radha Krishnan ji. Very nicely done. In this way, you too, along with us, will be reduced to the position of her maidservant, and your son as well will surely be degraded to the status of Rama's servant. The most blessed ladies of Rama's household will feel positively rejoiced, while as a sequel to Bharata's restriction, your daughter-in-law and her companions will feel unhappy. Seeing the aforesaid Manthara speaking most unkindly as above, the godlike Kaikeyi thereupon merely extolled the virtues of Sri Ram as follows. So the tradition goes. A knower of what is right, Sri Ram is a repository of virtues, disciplined, grateful, devoted to truth, upright, and the eldest of princes. He therefore deserves to be installed in the office of Prince Regent. The long-lived child Ram will look after his younger brothers and servants as a father does his children. How then do you feel distressed, O hunchback, to hear of his installation? After 100 years of Rama's installation, when Rama retires due to old age, Bharata too, the foremost of man, will inherit his ancestral throne in the natural course. When an occasion for rejoicing like the present one is at hand, and when a festive occasion similar to the one at hand is to come off in future, too in shape of Bharata's installation, no matter even if it comes after 100 years, how is it that, well known as you are for your wisdom, you feel agonized like this as though burning with jealousy, O Manthara? Precisely as Bharata is worthy of esteem to me, Rama, scion of Raghu, is even more so. Nay, the latter does greater service to me than to Kausalya. If the throne really goes to Ram, it would be equally Bharata's at the very time for Ram, a scion of Raghu, actually esteems his brothers just as his own self. Heaving a doleful sigh, Manthara, who was sore, distressed to hear Kaikeyi's reply, spoke to the latter as follows. एवं च त्वं सहास्माभिः तस्याः प्रेष्या भविष्यसि पुत्रश्च तव रामस्य प्रेष्यत्वं हि गमिष्यति हृष्टाः खलु भविष्यन्ति
रामस्य परमास्त्रियः प्रहृष्टा भविष्यन्ति स्नुषास्ते भरतक्षये तान् दृष्ट्वा परमप्रीतां ब्रुवन्तीं मन्थरां ततः रामस्यैव गुणान् देवी कैकेयी प्रशंसः धर्मज्ञो गुणवान् दन्तः कृतज्ञः सत्यवान् शुचिः रामो राजसुतो ज्येष्ठः यौवराज्यमतोऽर्हति भ्रातृन्भृत्यांश दीर्घायुः पितृवत् पालयिष्यति सन्तप्यसे कथं कुक्षे श्रुत्वा रामाभिषेचनम् भरतश्चापि रामस्य ध्रुवं वर्षशतात् परम् पितृपैतामहं राज्यम् अवाप्स्यति नरर्षभः सात्वमभ्युदये प्राप्ते दह्यमानेव मन्थरे भविष्यति च कल्याणे किमिदं परितप्यसे यथा वै भरतो माम्यः तथा भूयोऽपि राघवः कौसल्यातोऽतिरिक्तं च मम शुश्रूषते बहु राज्यं यदि हि रामस्य भरतस्यापि तत्तदा मन्यते हि यथात्मानं यथा भ्रातॄंस्तु राघवः कैकेय्या वचनं श्रुत्वा मन्थरा भृशदुःखिता दीर्घमुष्णं विनिश्वस्य कैकेयीमिदमब्रवीत्. Such beautiful verses, especially when she starts speaking of Rama's virtues, which comes in verse number 14. Mark that. Mark verse number 15 and mark verse number 18. Because she says, Kausalyate riktam cha mama shushrute bahu. Or when Kausalya is serving me. All that is Rama's description. How is he? Bhratrum Phrutyamsha Dirghayu Pitruvat Palyishyati. Whoever it is. You know, like a father, he will be a father to all. Or before that in 14, Dharmadnyaha, Gunavan, Dantaha, Krutadnyaha, Satyavan, Shuchi. All these are Rama's descriptions. So please mark these verses. We'll go ahead. Sajeev ji. Anarthadarshini Maurkhyat. The ending. Anarthadarshini Maurkhyat. नात्मानमवबुध्यसे आत्मानमवबुध्यसे नात्मानमवबुध्यसे. You are not able to understand. Na atmanamavabudhyase. You are not able to see. Okay. Natmanavabudhyase. Natmanamavabudhyase. Natmanavabudhyase. That you are not saying natmanamava. That is not happening. Natmanamavabudhyase. Correct. Now correct. Shokavyasanavistирणे. Shokavyasanavistирणे. Shokavya. Vitva there. Shokavyasanavistирणे. Majjanti dukkha-sagare. Majjanti dukkha-sagare. Bhavita Raghavo Raja. Bhavita Raghavo Raja. Raghavasya cha yassutaha. Raghavasya yas sutaha. Rajavamshatu bharataha. Rajavamshatu bharataha. Kaikeyi parihasyate. Kaikeyi parihasyate. Nahi rajnyasutah sarve. Nahi rajnyasutah sarve. Rajye tishthanti bhamini. Rajye tishthanti bhamini. Sthapyamaneshu sarveshu. Sthapyamaneshu sarveshu. Sumahananayo bhavet. Sumahananayo bhavet. Tasmad jyeshthe kaikeyi. Tasmad jyeshthe kaikeyi. Rajyatantrani parthivaha. Rajyatantrani parthivaha. Sthapayantyanavadyangi. Sthapayantyanavadyangi. Gunavatsvitareshvapi. Gunavastvitereshvapi. Gunavatsvita. Gunavastvita. No. Gunavatsvita.
स्वित गुण गुणवत्स्वितरेष्वपि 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 So गुणवत्सु इतरेषु अपि. Okay. असावत्यन्तनिर्भग्नः असावत्यन्तनिर्भग्नः तव पुत्रो भविष्यति तव पुत्रो भविष्यति अनाथवत्सुखेभ्यश्च अनाथवत्सुखेभ्यश्च राजवंशाच्च वत्सले राजवंशाच्च वत्सले साहं त्वदर्थे सम्प्राप्ता साहं त्वदर्थे सम्प्राप्ता त्वं तु मान्नावबुध्यसे त्वं तु मान्नावबुध्यसे सपत्नीवृद्धौ यामे त्वम् सपत्नीवृद्धौ यामे त्वं प्रदेयं दातुमर्हसि प्रदेयं दातुमर्हसि ध्रुवन्तु भरतं रामः ध्रुवं तु भरतं रामः प्राप्य राज्यमकण्टकम् प्राप्य राज्यमकण्टकम् देशान्तरन्नाययिता देशान्तरन्नाययिता लोकान्तरमथापि वा लोकान्तरमथापि वा बाल एव तु मातुल्यम् बाल एव तु मातुल्यं भरतो नायितस्त्वया भरतो नायितस्त्वया सन्निकर्षाच्च सौहार्दम् सन्निकर्षाच्च सौहार्दम् जायते स्थावरेष्विव जायते स्थावरेष्विव भरतानुवशात् सोऽपि भरतानुवशात् सोऽपि शत्रुघ्नस्तत्समं गतः शत्रुघ्नस्तत्समं गतः लक्ष्मणो हि यथा रामम् लक्ष्मणो हि यथा रामम् तथायं भरतं गतः तथायं भरतं गतः श्रूयते हि द्रुमः कश्चित् श्रूयते हि द्रुमः कश्चित् छित्तव्यो वनजीवनैः छेत्तव्यो वनजीवनैः सन्निकर्षादिशिकाभिः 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 मोचितः परमाद्भयात् मोचितः परमाद्भयात् अनर्थदर्शिनी मौर्ख्यात् नात्मानमवबुध्यसे शोकव्यसनविस्तीर्णे मज्जन्ति दुःखसागरे भविता राघवो राजा राघवस्य च यः सुतः राजवंशात्तु भरतः कैकेयी परिहास्यते न हि राज्ञसुता सर्वे राज्ये तिष्ठन्ति भामिनी स्थाप्यमानेषु सर्वेषु सुमहाननयो भवेत् तस्माज्ज्येष्ठे हि कैकेयी राज्यतन्त्राणि पार्थिवाः स्थापयन्त्यनवद्याङ्गी गुणवत्स्वितरेष्वपि असावत्यन्तनिर्भिघ्नः तव पुत्रो भविष्यति अनाथवत्सुखेभ्यश्च राजवंशाच्च वत्सले साहं त्वदर्थे सम्प्राप्ता त्वं तु मान्नावबुध्यसे सपत्नीवृद्धौ यामे त्वं प्रदेयं दातुमर्हसि ध्रुवं तु भरतं रामः प्राप्य राजमकण्टकं देशान्तरन्नाययिता लोकान्तरमथापि वा बाल एव तु मातुल्यं भरतो
तस्त्वया सन्निकर्षाच्च सौहार्दं जायते स्थावरेष्विव भरतानुवशात्सोऽपि शत्रुघ्नस्तत्समं गतः लक्ष्मणो हि यथा रामं तथायं भरतं गतः श्रूयते हि द्रुमः कश्चित् छेत्तव्यो वनजीवनैः सन्निकर्षादिशिकाभिः मोचितः परमाद्भयात्. Thank you, Sanjeev. See, unable to perceive the truth due to stupidity and about to sink in an ocean of misery, swollen through grief and adversity, you fail to assess your real position. Ram, a scion of Raghu, will be crowned king, and after him, he who is born as his son, whereas Bharata, O Kaikeyi, will be excluded from the royal line. All the sons of a king do not retain their hold on the throne, O proud woman. For if all are installed on a throne at one and the same time, a very great impropriety will be caused. Therefore, kings, O Kaikeyi, actually hand over the reins of government to the eldest son, even though others, that is the younger, may be full of virtues, O lady with faultless limbs. Like a child without a guardian, your aforesaid son will be altogether deprived of comforts and cast out from the royal dynasty. O lady full of affection for your child. Such as I am, I have come to you to awaken you to your own interests, while you do not recognize my worth in that you seek to bestow a reward on me on the exaltation of your poor wife. Having attained sovereignty, shorn of enemies, Ram, for his part, will surely send Bharat to exile or even to the other world. Even as a boy, Bharat, on the other hand, has been dispatched by you to his maternal uncles, while love is engendered through contiguity, even as among inanimate beings like trees and creepers. In obedience to the will of Bharat, the celebrate Shatrughna too left with him, inasmuch as the latter is devoted to Bharata in the same way as Lakshmana is to Ram. A certain tree marked down for being felled by those living on the produce of forest was actually saved from the great danger by thorny shrubs through sheer proximity. So it is heard. My God. what a what a simile it is given, right? Sannikarsha Shikabhi Mochita Paramantaya. Amazing. अनर्थदर्शिनी मौख्यात्मानमवबुध्यसे शोकव्यसनविस्तीर्णे मज्जन्ती दुःखसागरे भविता राघवो राजा राघवस्य च यः सुतः राजवंशात्तु भरतः कैकेयी परिहास्यते न हि राज्ञः सुताः सर्वे राज्ये तिष्ठन्ति भामिनी स्थाप्यमानेषु सर्वेषु सुमहाननयो भवेत् तस्मात् ज्येष्ठे हि कैकेयी राज्यतन्त्राणि पार्थिवाः स्थापयन्त्यनवद्याङ्गी गुणवत्स्वितरेष्वपि असावत्यन्तनिर्भग्नः तव पुत्रो भविष्यति अनाथवत् सुखेभ्यश्च राजवंशाच्च वत्सले साहन्त्वदर्थे सम्प्राप्ता त्वन्तु मान्नावबुध्यसे सपत्नी वृद्धौ यो मे त्वम् प्रदेयम् दातुमर्हसि ध्रुवन्तु भरतं रामः प्राप्य राज्यमकण्टकम् देशान्तरम् नाययिता लोकान्तरमथापि वा बाल एव तु मातुल्यम् भरतो नायितस्त्वया सन्निकर्षाच्च सौहार्दम् जायते स्थावरेष्विव भरतानुवशात् सोऽपि शत्रुघ्नस्तत्समं गतः लक्ष्मणो हि यथा रामम् तथायम् भरतं गतः श्रूयते हि द्रुमः कश्चित् छेत्तव्यो वनजीवनैः सन्निकर्षादिशिकाभिः मोचितः परमाद्भयात्. देखिए गोप्ता हि रामं सौमित्रिः
Kilati. Unstable, I think, Varshaji. Okay. Now is it okay? Yeah. Okay. Gopta hi Ramau Saumitrihi. Gopta hi Ramau Saumitrihi. Lakshmanan chapi Raghavah. Lakshmanan chapi Raghavah. Ashvinorivasav bhratram. Ashvinorivasav bhratram. Tayorlokeshu vishrutam. Tayorlokeshu vishrutam. Tasmanna Lakshmane Ramaha. Tasmanna Lakshmane Ramaha. Papam kinchit karishyati. Papam kinchit karishyati. Ramastu bharate papam. Ramastu bharate papam. Kuryadeva na samshayah. Uryadev na samshayah. Tasmad rajagृहादेव. Tasmat rajagृहादेव. Vanam gacchatu Raghavah. Vanam gacchatu Raghavah. Etadhirochate mahyam. Etadhirochate mahyam. Vrishanchapi hitantava. Vrisham chapi hitantava. Evante jnati pakshasya. Yevante gnati pakshasya. Shreyaschaiva bhavishyati. Shreyaschaiva bhavishyati. Yadi ched bharato dharma. Yadi ched bharato dharmat. Pitryav rajyamavapsyati. Pitryav rajyamavapsyati. Sate sukhochito balaha. Sate sukhochito balaha. Ramasya sahajo ripuhu. Ramasya sahajo ripuhu. Samruddharthasya nashtarthaha. Samruddharthasya nashtarthaha. Jivishyati katham vashe. Jivishyati katham vashe. Abhitrutamivāranye. Abhitrutamivaranye. Simhena gajayuthapam. Simhena gajayuthapam. Prachhadyamanau ramena. Prachhadyamanau ramena. Bharatantratumārhasi. Bharatantratumārhasi. Darpānirakrita purvam. Tarpanirakrita purvam. Tvaya saubhagyavataya. Tvaya saubhagyavataya. Rama mata sapatnite. Rama mata sapatnite. Katham vairannayapayet. Katham vairannayapayet. Yada cha Rama prithivimavapsyate. Yada cha Ramah prithivimavapsyate. Prabhutaratnakara shaila sanyuta. Prabhutaratnakara shaila sanyutam. Tadagamishyasya shubham parabhavam. Tadagamishyasya shubham parabhavam. Sahaiva dina bharatena bhamini. Sahaiva dina bharatena bhamini. Yada hi Rama prithivimavapsyate. Yada hi Ramah prithivimavapsyate. Dhruvam pranashto bharato bhavishyati. Dhruvam pranashto bharato bhavishyati. Ato hi sanchintaya rajyamatmaje. Ato hi sanchintaya rajyamatmaje. Parasya chaivasya vivasa karanam. Parasya chaivasya vivasa karanam. Om tatsat ityarshe Srimad Ramayane. Om tatsat ityashe Srimad Ramayane. Valmikiye Adi Kavye. Valmikiye Adi Kavye. Ayodhya Kande Ashtama Sargaha. Hari Om Tatsat.
अयोध्याकाण्डे अष्टमः सर्गः। हरि ओम् तत्सत्। गोप्ता हि रामौ सौमित्रिः लक्ष्मणं चापि राघवः अश्विनोरिव सौभ्रात्रं तयोर्लोकेषु विश्रुतं तस्मान्न लक्ष्मणे रामः पापं किञ्चित् करिष्यति रामस्तु भरते पापं कुर्यादेव न संशयः तस्मात् राजगृहादेव वनं गच्छतु राघवः एतद्धि रोचते मह्यं वृषं चापि हितं तव एवं ते ज्ञातिपक्षस्य श्रेयश्चैव भविष्यति यदि चेत् भरतो धर्मात् पितॄं राज्यमवाप्स्यति स ते सुखोचितो बालः रामस्य सहजो रिपुः समृद्धार्थस्य समृद्धार्थस्य नष्टार्थः जी जीविष्यति कथं वशे अभिद्रुतमिवारण्ये सिंहेन गजयूथपम् प्रच्छाद्यमानो रामेण भरतं त्रातुमर्हसि दर्पान्निराकृता पूर्वं त्वया सौभाग्यवत्तया राममता सपत्नी ते कथं वैरन्न यापयेत् यदा च रामः पृथिवीमिवाप्स्यते प्रभूतरत्नाकरशैलसंयुतां तदा गमिष्यस्य शुभं पराभवम् सहैव दीना भरतेन भामिनी यदा हि रामः पृथिवीमवाप्स्यते ध्रुवं प्रनष्टो भरतो भविष्यति अतो हि सञ्चिन्तय राज्यमात्मजे परस्य चैवास्य विवासकारणम्। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे अष्टमः सर्गः। ॐ तत्सत्। Indeed, Lakshmana, son of Sumitra, will protect Ram, and Ram too will protect Lakshman. Their brotherly love for each other, which is akin to the love of Ashwinis, is widely known in all worlds. Therefore, Ram will never do any wrong to Lakshmana against Bharata. However, he must perpetrate a wrong. There is no doubt about it. Therefore, let Ram, a scion of Raghu, retire to the woods, even from the palace. This alone appeals to me and is also supremely good for you. In case Bharat rightly secures his paternal throne as promised by his father, then only will the welfare of those like myself belonging to the side of your parents be ensured. Having lost his fortune, how will that boy of yours, a born enemy of Ram, whose object has been realized and deserving a life of ease, live in subjection to Ram? You ought to protect Bharata when, like the leader of a herd of elephants chased in a forest by a lion, he is overpowered by Ram. It is improbable that your co-wife Kausalya, mother of Ram, who has been slighted by you in the past out of pride born of your being loved by your husband, will not repay her grudge to you. Nay, when Ram secures dominion of the earth with its seas and mountains containing abundant jewels, you will at that time helplessly suffer unwelcome ignominy, alone in the shape of servitude, along with Bharata, O proud lady. As soon as Ram attains sovereignty of the globe, Bharat will surely meet his doom. Therefore, actually devise some means of securing sovereignty in favor of your son, Bharata, as well as an excuse for banishing Ram, his born enemy. Thus ends Canto 8, the Ayodhya Kanda of glorious Ramayana of Valmiki, the work of a Rishi and the oldest epic. गोप्ता हि रामं सौमित्रिः लक्ष्मणं चापि राघवः अश्विनोरिव सौभ्रात्रं तयोर्लोकेषु विश्रुतं तस्मान्न लक्ष्मणे रामः
पापं किञ्चित् करिष्यति रामस्तु भरते पापं कुर्यादेव न संशयः तस्माद् राजगृहादेव वरं गच्छतु राघवः एतद्धि रोचते मह्यं वृषं चापि हितं तव एवं ते ज्ञाति पक्षस्य श्रेयश्चैव भविष्यति यदि चेत् भरतो धर्मात् पित्र्यं राज्यमवाप्स्यति स ते सुखोचितो बालः रामस्य सहजोर्पुः समृद्धार्थस्य नष्टार्थः जीविष्यति कथं वशे अभिद्रुतमिवारण्ये सिंहेन गजयूथपं प्रच्छाद्यमानं रामेण भरतन्त्रातुमर्हसि दर्पान् निराकृता पूर्वं त्वया सौभाग्यवत्तया राममाता सपत्नी ते कथं वैरन्न यापयेत् यदा च रामः पृथिवीमवाप्स्यते प्रभूतरत्नाकरशैलसंयुतां तदा गमिष्यस्य शुभं पराभवं सहैव दीना भरतेन भामिनी यदा हि रामः पृथिवीमवाप्स्यते ध्रुवं प्रणष्टो भरतो भविष्यति अतो हि सञ्चिन्तय राज्यमात्मजे रस्य चैवास्य विवासकारणम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे अष्टमः सर्गः हरि ओम् तत्सत् श्री सीतारामचन्द्रार्पणमस्तु. We could easily finish the 8th sarga. Let's dive into the 9th sarga. We have about few minutes. We'll try to complete at least 15 verses, 5 each we will do. Nikhilaji will start first with you, first 5 verses. Eva mukta tu kaikeyi एवमुक्ता तु कैकेयी krodhena jwalitanana क्रोधेन ज्वलितानना दीर्घमुष्णं विनिश्वस्य दीर्घमुष्णो विनिश्वस्य मन्थरामिदमब्रवीत् मन्थरामिदमब्रवीत् अद्य राममितः क्षिप्रम् अद्य राममितः क्षिप्रम् वनं प्रस्थापयाम्यहम् वनं प्रस्थापयाम्यहम् यौवराज्ये भरतम् यौवराज्ये भरतम् क्षिप्रमद्याभिषेचये क्षिप्रमद्याभिषेचये इदं त्विदानीं सम्पश्य इदं त्विदानीं सम्पश्य येनोपायेन साधये येनोपायेन साधये भरतः प्राप्नुयाद् राज्यम् भरतः प्राप्नुयात् राज्यम् न तु रामः कथञ्चन न तु रामः कथञ्चन एवमुक्ता तु सा देव्या एवमुक्ता तु सा देव्या मन्थरा पापदर्शिनी मन्थरा पापदर्शिनी रामार्थमुपहिंसन्ति रामार्थमुपहिंसन्ति कैकेयीमिदमब्रवीत् कैकेयीमिदमब्रवीत् हन्तेदानीं प्रपश्यत्वम् अन्तेदानीं प्रपश्यत्वम् कैकेयी श्रूयतां वचः कैकेयी श्रूयतां वचः यथा ते भरतो राज्यम् यथा ते भरतो राज्यम् पुत्रः प्राप्स्यति केवलम् पुत्रः प्राप्स्यति केवलम् एवमुक्ता तु कैकेयी क्रोधेन ज्वलितानना दीर्घमुष्णौ विनिश्वस्य मन्थरामिदमब्रवीत् अद्य राममितः क्षिप्रं वनं प्रस्थापयाम्यहं यौवराज्ये भरतं क्षिप्रमद्याभिषेचये इदं त्विदानीं सम्पश्य केनोपायेन साधये भरतः प्राप्नुयात् राज्यं न तु रामः कथञ्चन एवमुक्ता तु सा देव्या मन्थरा पापदर्शिनी रामार्थमुपहिंसन्ति कैकेयीमिदमब्रवीत्
हन्तेदानीं प्रपश्यत्वं कैकेयी श्रूयतां वचः यथा ते भरतो राज्यं पुत्रः प्राप्स्यति केवलम् Heaving a doleful sigh when told thus, Kaikeyi, for her part, whose face was flushed with anger, spoke to Manthara as follows: I shall without delay dispatch Ram to the forest from here this very day, and shall further install Bharata in the office of Prince Regent without loss of time. Now just ponder over this. By what means should I be able to ensure that Bharata attains sovereignty and not Ram on any account? Addressed thus by the queen, Mamthara, of sinful mind, of her part, replied to Kaikeyi as follows, impairing the mundane interest of Sri Rama. Ah, presently see you, O Kaikeyi, what I do. Listen to my advice, whereby your son, Bharata, alone will attain sovereignty. एवमुक्ता तु कैकेयी क्रोधेन ज्वलितानना दीर्घमुष्णं विनिश्वस्य मन्थरामिदमब्रवीत् अद्य राममितः क्षिप्रं वनं प्रस्थापयाम्यहं यौवराज्ये भरतं क्षिप्रमद्याभिषेचये इदं त्विदानीं सम्पश्य केनोपायेन साधये भरतः प्राप्नुयाद् राज्यं न तु रामः कथञ्चन एवमुक्ता तु सा देव्या मन्थरा पापदर्शिनी रामार्थमुपहिंसन्ति कैकेयीमिदमब्रवीत् हन्तेदानीं प्रपश्यत्वं कैकेयी श्रूयतां वचः यथा ते भरतो राज्यं पुत्रः प्राप्स्यति केवलम् राधाकृष्ण जी किं न स्मरसि कैकेयी किं न स्मरसि कैकेयी स्मरन्ती वा निगूहसे स्मरन्तीवा निगूहसे यदुच्यमानमात्मार्थम् यदुच्यमानमात्मार्थम् मत्तस्त्वं श्रोतुमिच्छसि मत्तस्त्वं श्रोतुमिच्छसि मयोच्यमानं यदि ते मयोच्यमानै यदि ते श्रोतुं छन्दो विलासिनि श्रोतुं छन्दो विलासिनि श्रूयतामभिधास्यामि श्रूयतामभिधास्यामि श्रुत्वा चैतद्विधीयताम् श्रुत्वा चैतद्विधीयताम् श्रुत्वैवं वचनं तस्या श्रुत्वैवं वचनं तस्य मन्थरायास्तु कैकयी मन्थरायास्तु कैकयी किञ्चिदुत्थाय शयनात् किञ्चिदुत्थाय शयनात् स्वास्तीर्णादिदमब्रवीत् स्वास्तीर्णादिदमब्रवीत् स्वास्तीर्णात् स्वास्तीर्णादिदमब्रवीत् कथयस्व ममोपायम् कथयस्व ममोपायम् येनोपायेन मन्थरे केनोपायेन मन्थरे भरतः प्राप्नुयाद् राज्यम् भरतः प्राप्नुयात् राज्यम् न तु रामः कथञ्चन न तु रामः कथञ्चन एवमुक्ता तदा देव्या एवमुक्ता तदा देव्या मन्थरा पापदर्शिनी मन्थरा पापदर्शिनी रामार्थमुपहिंसन्ते रामार्थमुपहिंसन्ति कैकेयीमिदमब्रवीत् कैकेयीमिदमब्रवीत् किं न स्मरसि कैकेयी स्मरन्ती वा निगूहसे यदुच्यमानमात्मार्थं मत्तस्त्वं श्रोतुमिच्छसि मयोच्यमानै यदि ते श्रोतुं छन्दो विलासिनि श्रूयतामभिधास्यामि श्रुत्वा चैतद्विधीयताम् श्रुत्वैवं वचनं तस्या
मन्थरायस्तु कैकयी किं किञ्चिदुत्थाय शयनात् स्वास्थीर्णादिदमब्रवीत् कथयस्व ममोपायं केनोपायेन मन्थरे भरतः प्राप्नुयात् राज्यं न दुरामः कथञ्चन एवमुक्ता तदा देव्या मन्थरा पापदर्शिनी रामार्तमुपहिं सन्धि कैकेयीमिदमब्रवीत्. Since you wish to hear from me of the plan conducive to your interest, to your own interest, which has already been made known by you off and on, do you not remember it yourself? Or do you hide it from me, even though you remember it, O Kaikeyi? In your intention, if your intention is to hear of it as told by me, O lady full of charms, I shall presently tell you. Please listen, and when you have heard of it, it may be acted upon. Hearing this reply of the aforesaid Manthara, and rising a little out of deference mixed with curiosity from her bed, spread by herself, and therefore faultless Kaikeyi for her part spoke as follows. Point out to me the means by what device, O Manthara, may Bharat attain the sovereignty and not Ram in any case? Requested thus by the queen on that occasion, Manthara of sinful intent spoke to Kaikeyi as follows, crushing the interest of Sri Ram. किन्न स्मरसि कैकेयी स्मरन्ती वाणि गूहसे यदुच्यमानमात्मार्थं मत्तस्त्वं श्रोतुमिच्छसि मयोच्यमानं यदि ते श्रोतुं छन्दो विलासिनी श्रूयतामभिधास्यामि श्रुत्वा चैतद्विधीयताम् श्रुत्वैवं वचनं तस्या मन्थरायास्तु कैकेयी किञ्चिदुत्थाय शयनात् स्वास्तीर्णादिदमब्रवीत् कथयस्व ममोपायं केनोपायेन मन्थरे भरतः प्राप्नुयाद् राज्यं न तु रामः कथञ्चन एवमुक्ता तदा देव्या मन्थरा पापदर्शिनी रामार्थमुपहिंसन्ति कैकेयीमिदमब्रवीत्. सचित्सु पुरा देवासुरे युद्धे सह राजर्षिभिः पतिः अगच्छत्वामुपादाय देवराजस्य साह्यकृत् दिशमास्थाय कैकेयी दक्षिणान् दण्डकान् प्रति वैजयन्तमिति ख्यातम् पुरं यत्र तिमिध्वजः सशम्बर इति ख्यातः शतमायो महासुरः ददौ शक्रस्य सङ्ग्रामम् देवसङ्घैरनिर्जितः तस्मिन् महति सङ्ग्रामे पुरुषान् शतविक्षतान् रात्रौ प्रसुप्तान् घ्नन्ति स्म तरसापास्य राक्षसाः तत्राकरोन्महायुद्धम् राजा दशरथस्तदा असुरैश्च महाबाहुः शस्त्रैश्च शकलीकृतः अपवाह्य त्वया देवी
अपवाह्य त्वया देवी अपवाह्यत्वया अपवाह्य त्वया देवी सङ्ग्रामान्नष्टचेतनः सङ्ग्रामान्नष्टचेतनः तत्रापि विक्षतः शस्त्रैः तत्रापि विक्षतः शस्त्रैः पतिस्ते रक्षितस्त्वया पतिस्ते रक्षितस्त्वया पुरा देवासुरे युद्धे सह राजर्षिभिः पतिः अगच्छत्वामुपादाय देवराजस्य साह्यकृत् दिशमास्थाय कैकेयी दक्षिणां दण्डकान् प्रति वैजयन्तमिति ख्यातं पुरं यत्र तिमिध्वजः सशम्बर इति ख्यातः शतमायो महासुरः ददौ शक्रस्य सङ्ग्रामं देवसङ्घैरनिर्जितः तस्मिन् महति सङ्ग्रामे पुरुषान् शतविक्षतान् रात्रौ प्रसुप्तान् घ्नन्ति स्म तरसापास्य राक्षसाः तत्राकरोन्महायुद्धं राजा दशरथस्तदा असुरैश्च महाबाहुः शस्त्रैश्च शकलीकृतः अपवाह्यत्वया देवी सङ्ग्रामान्नष्टचेतनः तत्रापि विक्षतः शस्त्रैः पतिस्ते रक्षितस्त्वया. Proceeding in the southerly direction in order to help the cause of Indra, the ruler of gods, in a war between gods and demons in the former days, along with other dependent royal sages, and taking you with him, your husband, Emperor Dasharath, O Kaikeyi, marched against the city known by the name Vaijayanta in the Dandaka forest, where lived the demon Timidhvaja, so called because his ensign bore the emblem of Timi, a species of fish of enormous size. Also known as Shambara, the great demon who knew hundreds of conjuring tricks and could not be conquered even by hosts of God, offered battle to Indra. Quickly carrying off from their beds at the night, the warriors, injured and grievously wounded in the course of that great conflict, and lying fast asleep, the ogre-like demons used to make short work of them. There Emperor Dasharath fought a great battle with demons, and the mighty armed hero was lacerated with weapons and missiles on that occasion. Having been removed in an unconscious state from the field of battle by you, O glorious lady, your husband King Dasharatha was mangled with weapons even there and saved by you by being taken to a still safer retreat. पुरा देवासुरे युद्धे सह राजर्षिभिः पतिः अगच्छत्वामुपादाय देवराजस्य साह्यकृत् दिशमास्थाय कैकेयी दक्षिणान् दण्डकान् प्रति वैजयन्तमिति ख्यातं पुरं यत्र तिमिध्वजः सशम्बर इति ख्यातः शतमायो महासुरः ददौ शक्रस्य सङ्ग्रामं देवसङ्घैरनिर्जितः तत्राकरोन्महायुद्धं राजा दशरथस्तदा असुरैश्च महाबाहुः शस्त्रैश्च शकलीकृतः अपवाह्यत्वया देवी सङ्ग्रामान्नष्टचेतनः तत्रापि विक्षतः शस्त्रैः पतिस्ते रक्षितस्त्वया. Also by her, we have got 50 more verses after this. Hopefully next session, whenever we meet, we would be able to complete the chapter. That's on today's session. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadahya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om. Shri Gurubhyo Namaha. Harihi Om. Shri Sita Ramachandrarpanamastu. Hello everyone. Thank you for joining. Let's meet after 2 weeks. Thank you, Ushaji.
Thank ಹರಿ you. ಓಂ Thank you, ಹರಿ Lalita Thank you, ma. Ashaji. ಥ್ಯಾಂಕ್ ಯು. Hari Om. ಹೊಡೆದಿರ್ತದೆ